श्रीगुरुभ्यो नमः। हरि ओम्। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनाम् मुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पताः शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचभिर्वाजनीपति धीनामभित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः दुष्टुवागुंसस्तनूभिः व्यशेमदेवहितं जदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अभत्वं माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठते सर्वं जगदिदं त्वयि लयमेष्यते सर्वं जगदिदं त्वयि प्रत्येते त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः सुवरों गणाधीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रुद्धम् एतत्तव मनुस्वरूपम् अकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् इन्दुरुत्तररूपम् नाथसन्धानम् संहिता सन्धिः ऐषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुबोधितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ हर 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 ॐ नमः
नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भदाय च दूरे भदाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः आर्ह्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्व्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञात्रं च मे सोश्च मे प्रसोश्च मे श्रेयं च मे लयश्च वर्धं च मे अमृतं च मे यक्ष्मं च मे रामयश्च मे जीवादश्च मे दीर्घायुध्वं च मे नमित्रं च मे भयं च मे सुगं च मे शयनं च मे सौषा च मे सुदिनं च मे ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तत्सवितुर्वरेण्यं मा तत्सवितुर्वरेण्यं ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तयद्भवेत् तत्सर्वं संयतां देवनारायणि नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समस्वसाहीश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मयः पितासो एमिति मामत्वा समस्वसाहीश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात्कारुण्यभावेन रक्ष रक्षसाईश्वरः हरिः ओं दत्तत्रैवाईश्वरार्पणोऽस्तु श्रीगुरुभ्यो नमः हरिः ओम् भजोरे गणनाथं भजोरे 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 गणनाथं भजोरे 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 गणनाथं अभयप्रदायक आनन्ददायक अभयप्रदायक आनन्ददायक शिवानन्दनं भजोरे गणनाथं भजोरे शिवानन्दनं भजोरे गणनाथं भजोरे गणनाथं भजोरे भजोरे शिव
शिवनन्दनं भजरे गणनाथं भजरे भजरे गणनाथं भजरे भजरे गणनाथं भजरे बुद्धिप्रदायक पापविनाशक बुद्धिप्रदायक पापविनाशक विघ्नेशं भजरे विघ्नेशं भजरे अभयप्रदायक आनन्ददायक भयप्रदायक आनन्ददायक शिवनन्दनं भजरे गणनाथं भजरे शिवनन्दनं भजरे गणनाथं भजरे शिवनन्दनं भजरे गणनाथं भजरे शिवनन्दनं भजरे गणनाथं भजरे भजरे गणनाथं भजरे गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरुदेवा जय देवा सत्य साई चिदंबरा जय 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 करुणाकरा जय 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 अखिलेश्वरा जय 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 शिरीश्वरा बोलो जय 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 परमेश्वरा बोलो जय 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 परमेश्वरा गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरा गुरुदेवा जय देवा सत्य साई चिदंबरा जय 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 करुणाकरा जय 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 अखिलेश्वरा जय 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 गिरीश्वरा बोलो जय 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 परमेश्वरा बोलो जय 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 परमेश्वरा ओम जग जननी साई माता ओम जग जननी साई माता ओंकार रूपिणी साई माता
జగజననీ సాయి మాత అభయ ప్రదాయిని సాయి మాత సాయి మాత సత్య సాయి మాత సరస్వతి సాయి మాత సరస్వతి సాయి మాత అనాథ రక్షతి సాయి మాత జగజననీ సాయి మాత ఓంకార రూపిణి సాయి మాత జగజననీ సాయి మాత అభయ ప్రదాయిని సాయి మాత సాయి మాత సత్య సాయి మాత సాయి మాత సత్య సాయి మాత అనాథ రక్షతి సాయి మాత అనాథ రక్షతి సాయి మాత అనాథ రక్షతి సాయి మాత జగజననీ సాయి మాత బాబా మా దేవా సాయి బాబా మహాదేవా श्रीराम जय राम जय जय राम राम जय राम जय जय राम श्रीराम
साई राम एक नाम सुंदर नाम बोला साई राम एक नाम सुंदर नाम साई द्वारकमाई प्रशांतिवासी साई मृत्युंजयाय नमः मृत्युंजयाय नमः त्र्यंबकाय नमः लिंगेश्वराय नमः ईश्वराय नमः ओम नमः शिवाय नमः ओम नमः शिवाय नमः ओम नमः शिवाय नमः ईश्वराय नमः मृत्युंजयाय नमः त्र्यंबकाय नमः लिंगेश्वराय नमः ईश्वराय नमः ओम नमः शिवाय नमः ओम नमः शिवाय नमः शिवाय नमः ईश्वराय नमः मृत्युंजयाय नमः जय हो गोपालना जय हो गोपालना जय हो नारायण जय हो जनार्दन जय हो निरंजन जय हो निरंजन जय हो गोपालना जय हो नारायण जय हो जनार्दन जय हो निरंजन जय हो निरंजन गोपालना जय हो नारायण शांति शांति समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति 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 जय बोलो भगवान श्री सत्य साई बाबा जी की।